नमस्ते प्रिय प्रेक्षकः। अत्र कल्याणवर्मणः सारावली इति कृतिः योगविषयं प्रतिपादयति। अत्र योगविषये च सप्तदशाध्याये चतुर्ग्रहयोगचिन्तामेव अहं करोमि। अत्र चतुर्ग्रहयोगे आगताः ग्रहाः के भवन्ति? त्रयः शुभग्रहाः, एकः पापग्रहश्च अस्मिन् योगे अन्तर्भवन्ति। अत्र पापग्रहः कुजः भवति, शुभग्रहाः चन्द्रः, चन्द्रपुत्रः बुधः, पुनः शुक्रः भवति। बुधशुक्रयोः दिग्ग्रहयोगः अत्यन्तं शक्तिदायकयोगं भवति। दिग्ग्रहयोगे अस्मिन् योगे समीचीनत्वं न दृश्यते, असमीचीनत्वमेव वर्तते अस्मिन् योगे। शुभयोगः इति वक्तुं न शक्यते, अशुभयोगः एव अस्मिन् योगे आचार्यः निर्दिशति। आदावेव भवन्तः श्लोकमिमं पठन्तु। कलहरुचिर्निद्रालुर्नीचस्यात् वन्धकीपतिः सुभगः बन्धुद्वेष्टः अडनसुखी शशिकुजबुधभार्गवैः सहितः। अतः अत्र चतुर्ग्रहाणां योगे जातः पुमान् कः भवति? सः कलहरुचिः भवति, सः कलहायमानः भवति, कलहतल्परः भवति इत्यर्थः। पुनः सः निद्रालुः भवति, सः सदा निद्रातल्परः भवति। अतः स्वस्य जीविते निद्रालुः भूत्वा स्वकर्मसु विमुखः भवति अयं जनः इत्यर्थः। निद्रालुः यदि निद्रालुः भवति तर्हि स्वकर्मसु विमुखः भूत्वा एव सः निद्रालुः भवति। अस्य कार्यगौरवं न विद्यते इत्यर्थः। सः नीचः भवति, सः अनुचितकर्मसु तल्परः भवति, नीचाचार्येषु कर्मणः। अतः नीचानाम् आचारेषु तल्परः भूत्वा सात्विकरीतिं सः न अनुकरोति इत्यर्थः। पुनः सः वन्धकीपतिः भवति अथवा वर्धकीपतिः इत्यपि वक्तुं शक्यते। सः व्यभिचारशीलायाः भर्ता भवति इत्यर्थः। पुनः सः सुभगः भवति, सौभाग्ययुक्तः भवति। यद्यपि सः निद्रालुः भवति, बन्धकीपतिः भवति, कलहप्रियः भवति, तथापि सः सुभगशीलः भवति इत्यर्थः। पुनः सः बन्धुद्वेष्टः भवति, बन्धुभिः परित्यक्तः भवति अयं जनः इत्यर्थः। पुनः सः अडनसुखी भवति, सः यात्रायामेव अस्य ताल्पर्यम् अस्ति, सः सर्वदा पर्यटनसुखम् अभिलषति। ईदृशः नरः एव योगादस्मात् जायते। धन्यवादः।